वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे एतदस्ति नवविंशतितमं सत्रम्। शुद्धिकौमुदी पुस्तके षडधिकशततमं पृष्ठं वयं पश्यन्तः आस्म। तत्र अन्तिमं वाक्यम् एकं शिष्टम् आसीत्, तत् इदानीं पठामः। तत्र अन्तिमं वाक्यम् एवमस्ति: अभिभावकाः छात्राणां विद्याभ्यासविषये अवधानवन्तः स्युः। छात्राः विद्यालयेषु पठन्ति, विद्याभ्यासं कुर्वन्ति। तेषां शिक्षणविषये शिक्षकाः अवधानं कुर्वन्ति एव। तथापि तदेव न पर्याप्तम्। छात्राः कञ्चित् कालमेव शिक्षकाणां पुरतः तिष्ठन्ति, अनन्तरं ते यदा गृहं गच्छन्ति तस्मिन्नपि काले कैश्चित् अवधानं दातव्यम्। कैः दातव्यम् इति चेत् ये अभिभावकाः सन्ति तैः छात्राणां विद्याभ्यासविषये अवधानं कर्तव्यम् इति एतस्य वाक्यस्य प्रयोक्तुः आशयः। अभिभावकाः छात्राणां विद्याभ्यासविषये अवधानवन्तः स्युः। अत्र अभिभावकाः इति कस्यचित् शब्दस्य प्रयोगः कृतः अस्ति। के ते अभिभावकाः? छात्राणां मातापितरः इत्यर्थः। देशस्य बहुषु राज्येषु छात्राणां मातापितरः इत्यर्थे एतस्य शब्दस्य प्रयोगः अस्ति, श्रूयते। शिक्षकाः, छात्राः तथैव अभिभावकाः, एतेषां मध्ये कदाचित् मेलनम् आवश्यकम् इत्यादीनि वाक्यानि श्रूयन्ते। अभिभावकशब्दस्य विषये इदानीं किञ्चित् चिन्तनं क्रियते। अभिभावकाः इति अस्थाने तर्हि किं वक्तव्यम् इति चेत् पालकाः, पोषकाः, पितरः इत्यादयः शब्दाः अत्र प्रयोक्तुम् अर्हाः। विद्यालये शिक्षकाः अवधानं यच्छन्ति, गृहे अपि पालकाः वा पितरः वा पोषकाः वा अवधानं कुर्युः इति प्रयोगः करणीयः, न तु अभिभावकाः इति। किमर्थम् इति चेत् अभिभावकपदेन अत्र पालनपोषणकर्तारः इष्टाः, किन्तु तादृशस्य अर्थस्य अभिव्यञ्जने अभिभावकपदस्य सामर्थ्यं नास्ति इति भाति। सामर्थ्यं नास्ति इति भाति। किमर्थम् इति चेत् अभि इति उपसर्गेण युक्तः
भूसत्तायामिति धातुः भू धातुः सः ण्यन्तः वा भवतु अण्यन्तः वा भवतु निजन्तः वा भवतु अनिजन्तः वा भवतु तस्य भावकः इत्येव रूपं भवति। सः शब्दः अभिभावक इति शब्दः तिरस्कारादि अर्थं ददाति न तु पोषणाद्यर्थं। वस्तुतः अभिभावक शब्दस्य कः अर्थः इति चेत् आत्तगर्वोऽभिभूतः स्यात् इति अमरः। अभिभूतः सः एव अभिभावकः। अभिभूतः नाम कः इति चेत् आत्तगर्वः। यः गर्वं प्राप्तवान् अस्ति सः भवति अभिभूतः। अतः एव अभिभवः नाम तिरस्कारः इति अर्थः अस्ति। अतः अभिभूतः अथवा अभिभावकः इति शब्दस्य सः अर्थः अस्ति। आत्तगर्वः सः अर्थः अस्ति। अन्ये कोशकाराः अपि एतादृशमेव अर्थं लिखितवन्तः दृश्यन्ते। अभिभावक इति पदं तु संस्कृतमेव, किन्तु सः पोषकाद्यर्थेषु कथं प्रयुज्यते इति तु अस्माभिः न ज्ञायते। साधुत्वकथनप्रकारमपि वयं तु न जानीमः इति ग्रन्थकारः स्पष्टतया लिखति। देशस्य बहुषु भागेषु प्रयोगः अस्ति। अभिभावकानां मेलनं क्रियते। छात्रान् यदि दण्डयामः तर्हि अभिभावकाः कुप्यन्ति। एतादृशवाक्यानि श्रूयन्ते। किन्तु अभिभावकशब्दस्य पितरः पोषकाः पालनकर्तारः इति अर्थस्तु न भवति इति ग्रन्थकारस्य आशयः अस्ति। अतः वयं तस्य परिहारं कुर्मः चेदेव उत्तमम्। अग्रिमं वाक्यं स्वीकुर्मः। सः नितरां चाणाक्षः अस्ति। नितरां चाणाक्षः। चाणाक्षः इति अपशब्दः। चतुरः इति निपुणः इति कुशलः इति वा पदान्तरं तत्र प्रयोक्तव्यम्। सः अत्यन्तं चतुरः अस्ति, बुद्धिमान् अस्ति, कुशलः अस्ति, एवं किमपि वाक्यं प्रयोक्तव्यम्। वक्ता अत्र चतुरमतित्वं नैपुण्यं वा निर्देष्टुम् इच्छति। चाणाक्षः इति तु असंस्कृतः शब्दः। अस्माकम् आश्चर्यं भवेत्, किन्तु कोशे कुत्रापि चाणाक्षशब्दः न दृश्यते। प्रसिद्धेषु संस्कृतकोशेषु कुत्रापि चाणाक्षशब्दः न दृश्यते। अतः सः शब्दः परिहरणीयः। चतुरनिपुणादयः यथा योग्यं प्रयोक्तव्याः। चाणाक्षशब्दः परिहर्तव्यः। न ज्ञायते कथम् आगतं व्यवहारं प्रति इति। कदाचित् चाणक्यः नितरां चतुरः आसीत्, अतः सः चाणक्यः इति कथयित्वा गच्छता कालेन चाणक्यशब्द एव चाणाक्षः इति किमपि रूपान्तरं प्राप्नोत् वा न ज्ञायते। किन्तु चाणाक्षशब्दस्तु कोशे नास्ति। अतः तस्य परिहारः एव वरम्। ततः अग्रिमं वाक्यम् अस्ति।
पञ्चवादनपर्यन्तम् एतत् कार्यं समापनीयम् अस्ति मया। किञ्चित् मित्रं वयं पश्यामः। तत् मित्रं किमपि कार्ये व्यस्तं भवति। अस्माभिः सह सम्भाषणं कर्तुमपि तस्य अधिकः समयः नास्ति। सः वदति, अहम् अत्यन्तं कार्यव्यापृतः अस्मि, किञ्चित् कार्यं कुर्वन् अस्मि, एतत् कार्यं 5 वादनपर्यन्तं मया समापनीयमेव इति वदति। तादृशे प्रसंगे इदं वाक्यमस्ति, 5 वादनपर्यन्तम् एतत् कार्यं समापनीयम् अस्ति मया। वस्तुतः किं वक्तव्यम् इति चेत् 5 वादनाभ्यन्तरे एतत् कार्यं समापनीयम् इति प्रयोक्तव्यम्। 5 वादनपर्यन्तं समापनम् इत्येषा न संस्कृतशैली। 5 वादनात् पूर्वं यदा कदाचित् एतत् कार्यं समापनीयम् इति वाक्यप्रयोक्तुः आशयः। 5 वादनम् इत्युक्ते साक्षात् 5 वादने एव समापनीयम् इति न। 5 वादनात् पूर्वं यदा कदापि 4 वादने वा 3 वादने वा 2 वादने वा एतत् कार्यं समापनीयम्। अतः सः वदन् अस्ति 5 वादनपर्यन्तम् एतत् समापनीयम् इति। किमर्थम् एवं प्रयोगः आगतः इति चेत् प्रायः अयमेव आशयः 5 बजे तक इति वाक्येन प्रकाश्यते हिंदी भाषया। हिंदी भाषया तो एवं प्रयोगः क्रियते एव। किमपि कार्यमस्ति काम एतद् 5 बजे तक समापनीयमस्ति, तत्र तु तथैव प्रयोगः क्रियते। प्रायः तस्यैव अनुवादः 5 वादनपर्यन्तम् इति। शब्दानुवादः कृतः अत्र, न तु भावानुवादः। साक्षात् एकैकस्य शब्दस्य अनुवादः कृतः अस्ति। 5 बजे तक 5 वादनपर्यन्तम्। पर्यन्त शब्दः सीमां निर्दिशति। अवधि निर्देशावसरे तस्य प्रयोगः भवितुम् अर्हति। अत्र तु अवधि निर्देशः न इष्टः। 5 वादनपर्यन्तं यदा कदापि 3 वादनेपि भवितुम् अर्हति। अतः अवधि निर्देशः अत्र न इष्टः। अतः अभ्यन्तर शब्दस्य प्रयोगः एव अत्र समुचितः। बहूनां कार्यकर्तॄणां मुखात् एतद् वाक्यं श्रूयते। मया 5 वादनपर्यन्तं तत्र भवितव्यम्। काचित् गोष्ठी समायोजिता भविष्यति। कस्मिन् समये तत्र उपस्थितैः भवितव्यं प्रश्नः क्रियते। उत्तरं वदन्ति 5 वादनपर्यन्तं तत्र भवितव्यम्। एषा न संस्कृतशैली। 5 वादनाभ्यन्तरे तत्र भवितव्यम् इत्येव प्रयोगः वरम्। अग्रिमं वाक्यमस्ति, वस्तूनि एकत्रीकृत्य नयतु भवति। बहूनि वस्तूनि सन्ति। तानि वस्तूनि यत्र कुत्रापि विकीर्णानि सन्ति। तानि सर्वाणि एकत्रीकृत्य भवति नयतु इति वाक्यप्रयोगः कृतः अस्ति। एकत्रीकृत्य इति अपशब्दः। तर्हि किं वक्तव्यं? संगृह्य इति वा समाहृत्य इति वा
प्रयोक्तव्यम्। किमर्थम् इति चेत् एकत्रीकृत्य इत्यत्र च्वि प्रत्ययः। च्वि प्रत्यय विषये किंचित् विस्तरेण ज्ञातव्यम् अस्माभिः। अष्टोत्तरशततमं पृष्ठं पश्यन्तु। च्वि प्रत्यय विधायकं सूत्रम् कृभ्वस्ति योगे संपद्यकर्तरि च्विः इति सूत्रम्। तस्य वृत्तिवाक्यम् अस्ति विकारात्मतां प्राप्नुवत्यां प्रकृतौ वर्तमानात् विकारशब्दात् स्वार्थे च्विः वा स्यात् करोत्यादिभिः योगे इति। तस्य पुनः टिप्पणी अस्ति। टिप्पण्याम् एवं लिख्यते येन रूपेण प्रागभूतं तेन रूपेण तस्य भावः इति फलितः अर्थः। येन रूपेण प्राक् अभूतं, पूर्वं तस्मिन् रूपे नासीत्, इदानीं जातमस्ति, तादृशे अर्थे तस्य प्रयोगः इति फलितः अर्थः। एवं च यत्र प्रकृतिस्वरूपमेव विकाररूपताम् आपद्यमानं विवक्ष्यते तत्र अयं प्रत्ययः। इत्युक्ते प्रकृतिः विकृतिः तद्वयमपि समानमेव भवति। पूर्वं तादृशे रूपे नासीत्, रूपपरिवर्तनं जातं, तस्मिन् अर्थे च्वि प्रत्ययस्य प्रयोगः क्रियते इति। एवञ्च सिद्धं यत् प्रकृतिविकृतिभावे सति एव, प्रकृतिविकृतिभावे सति एव च्वि प्रत्ययः क्रियते इति। सरलीकरोति, दीर्घीकरोति, स्पष्टीकरोति, विशदीकरोति इत्यादीनि अत्र उदाहरणानि। संस्कृतकार्यकर्तारः वयं जानीमः एव, संस्कृतभाषायाः सरलीकरणं कुर्मः इति वाक्यप्रयोगः अस्माभिः न करणीयः। क्रियते चेत् किं भवति? संस्कृतं पूर्वं सरलं न आसीत्, वयमिदानीं सरलीकरणं कुर्वन्तः स्मः इति अर्थः सिद्ध्यति। तदर्थम् अस्मदीयं संस्कृतं सरलीकृतं संस्कृतं न स्मः। अतः सरलीकरोति, एवमेव दीर्घीकरोति, स्पष्टीकरोति, विशदीकरोति, समानः विषयः। पूर्वं स्पष्टः नासीत्, इदानीं स्पष्टः क्रियते, तदा स्पष्टीकरोति। पूर्वं विशदः नासीत्, इदानीं विशदः क्रियते, अतः विशदीक्रियते, विशदीकरोति। एतादृशानि उदाहरणानि युज्यन्ते। इदानीम् एकत्रीकरोति इत्येतत् उदाहरणं परिशीलयाम तावत्। एकत्रीकरोति इत्यत्र एकस्मिन् स्थले स्थापनम् आनयनञ्च वक्तुम् इष्यते, विवक्ष्यते, न तु प्रकृतिविकृतिभावः। यथा पूर्वतनेषु उदाहरणेषु सर्वत्रापि प्रकृतिविकृतिभावः अस्ति, अत्र एकत्रीकरोति इत्यत्र प्रकृतिविकृतिभावः नास्ति। अतः च्वि प्रत्ययः अस्थाने। प्रयोगोऽयं बहुत्र संस्कृतज्ञैः एव क्रियमाणः दृश्यते, तत्तु अनवधानात् इति भाति। प्रकृतिप्रत्यय विधायक सूत्रादिकम् अपरिशीलयद्भिः कैश्चित् तादृशः प्रयोगः
क्रियेत किन्तु तावता न तस्य साधुता। अतः अस्माभिः एतादृशेषु प्रसंगेषु सर्वाणि वस्तूनि संगृह्य नीयते। सः सर्वाणि वस्तूनि समाहरति अथवा संगृह्णाति इति वक्तव्यं, न तु एकत्रीकरोति इति। अग्रिमं वाक्यं परिशीलयामः। कश्चन सुदीर्घं भाषणं कृतवान्। अन्ते सः वदति, एतावत्पर्यन्तं यत् उक्तं तत् इदानीं क्रोढीकृत्य वदामि इति। क्रोढीकृत्य इति अल्पप्राणः डकारः अत्र, क्रोढीकृत्य महाप्राणः ढकारः इति वा अपशब्दः एव। क्रोढीकृत्य इति क्रोढीकृत्य इति एतौ द्वौ अपि अपशब्दौ एव। अत्रापि संगृह्य इति प्रयोगः भवितुम् अर्हति। एतावत्पर्यन्तम् अहं यदुक्तवान् तत्सर्वम् इदानीं संगृह्य वदामि, एवं वक्तव्यं भवेत्। उक्तस्य अयं सारः इति वाक्यान्तरं वा प्रयोक्तव्यम्। एतावत्पर्यन्तम् अहं बहु उक्तवान्, उक्तस्य एषः सारः अस्ति इति वा प्रयोगः करणीयः। किमर्थम् इति चेत् क्रोडपदस्य अंक वक्षो वराहादयः अर्थाः। कोशो यथा क्रोड शनौ सूकरेण न पुमान् अंकवक्षसोः इति मेदिनीकोशः अस्ति। क्रोडीकरणं नाम आलिङ्गनम् इत्यर्थः। क्रोडीकरणं नाम संग्रहणं, सम्मेलनम् इत्यादयः अर्थाः न सन्ति तस्य। तस्मात् क्रोडीकृत्य इति प्रयोगः संग्रहार्थे अयुक्तः एव। क्रोढीकृत्य इत्येतत् महाप्राणोपेतं ढकारोपेतं रूपं तु सर्वथा असाधु एव। एषः प्रयोगः अपि बहूनां मुखात् श्रूयते। अहम् अन्ते सर्वं क्रोडीकृत्य पुनः कथयामि, न संगृह्य कथयामि इत्येवं प्रयोगः करणीयः। तस्मिन् पृष्ठे अन्तिमं वाक्यमस्ति। बान्धवाः कुलमिच्छन्ति मृष्टान्नम् इतरे जनाः। प्रसिद्धः एव कश्चन श्लोकः अस्ति। विवाह प्रसंगे कीदृशं चिन्तनं क्रियते इति चेत्, कन्या वरयते रूपं माता वित्तं पिता श्रुतं बान्धवाः कुलमिच्छन्ति मृष्टान्नमितरे जनाः इति तत्र तत्र एषः श्लोकः श्रूयते। तत्र अन्ते अस्ति इतरे जनाः मृष्टान्नम् इच्छन्ति। अन्ये बान्धवाः जनाः सन्ति, तेषां का अपेक्षा इति चेत् उत्तमं भोजनं भवेत्। मृष्टान्नं लभ्यते चेत् ते सन्तुष्टाः भवन्ति। मृष्टान्नम् इतरे जनाः इति वाक्यं तत्र श्रूयते। ग्रन्थकारः लिखति मिष्टान्नम् इति प्रयोक्तव्यं, न तु मृष्टान्नं। मिष्टान्नम् इति प्रयोक्तव्यं। किमर्थं नाम मिष्टं नाम मधुररससहितं। मिषु सेचने इति धातुः, तस्य कृतप्रत्ययः। विवाहादिषु मिष्टमेव इष्यते जनैः। शुद्ध्यर्थकात् मृजु धातोः, मृजु शुद्धौ इति धातुः,
मृज धातोः कृप्त कृत प्रत्यये मृष्टम् इति रूपं सिद्धं भवति। तदा च अर्थः भवेत् क्षालितं शुद्धम् इत्यादिकम्। धातुः एव मृजु शुद्धौ, क्तप्रत्यये कृते सति मृष्टम् इति रूपं सिद्धं, तस्य अर्थः भवति शुद्धम् इति वा क्षालितम् इति वा। स च अर्थः अत्र न अभिप्रेतः। अत्र तु अभिप्रेतः अर्थः रुचिकरं भोजनं, मृष्टान्नम् इति शब्देन रुचिकरं भोजनम् इति वक्तुमिच्छति वक्ता, किन्तु सः अर्थः न सिद्ध्यते। तस्मात् मिष्टम् इति प्रयोक्तव्यं, न तु मृष्टम् इति ग्रन्थकारस्य आशयः अस्ति। अत्र अहं किञ्चित् विप्रतिपत्तिं कथयितुम् इच्छामि। विप्रतिपत्तिकथनम् इति न, अन्यथापि मृष्टशब्दस्य रुचिकरम् इत्यर्थेपि प्रयोगः, प्रामाणिकः प्रयोगः तत्र तत्र दृश्यते। अहम् एकम् उदाहरणं वक्तुम् इच्छामि। वाल्मीकिरामायणे 75तमे सर्गे 34तमः श्लोकः अस्ति। पुत्रदारैश्च भृत्यैश्च स्वगृहे परिवारितः स एको मृष्टमश्नातु यस्यार्योनुमते गतः। इदं भरतस्य वचनमस्ति। भरतः वदन्नस्ति, श्रीरामस्य वनगमनं येन केनचित् अनुमतम् इत्यस्ति चेत् सः सर्वथा अयोग्यः। कीदृशः सः अयोग्यः इति चेत् सः एकः एव गृहे उपविश्य मृष्टम् अन्नं खादतु, मृष्टभोजनं करोतु, मृष्टम् अश्नातु। यत्किंचित् मधुरादिकम् अस्ति चेत्, रुचिकरम् अस्ति चेत् अन्यैः सह सम्मिभज्य खादनीयम्। तादृशं यः न करोति सः अयोग्यः भवति। श्रीरामस्य वनगमनं येन अनुमन्यते सः एकः एव उपविश्य मृष्टभोजनं, मृष्टम् अश्नातु इति भरतस्य वचनं। तस्मिन्नेव वाल्मीकिरामायणे पुनः 91तमे सर्गे भरतः सैन्यादिभिः परिवृतः सन् अरण्यं गच्छति, भरद्वाजमहर्षेः आश्रमं गच्छति, महर्षिः तस्य स्वागतं करोति, सर्वेषां भोजनादिव्यवस्थाम् अहं करिष्यामि इति चिन्तयति। सः वदति तपश्शक्त्या करोति इति। किं जातं भरद्वाजस्य प्रभावकारणतः इति चेत् बभूवुर्वनपार्श्वेषु कूपाः पायसकर्दमाः ताश्च कामदुघा गावो द्रुमाश्चासन् मधुच्युतः। 91तमे सर्गे 69तमः श्लोकः। 70तमः श्लोकः अस्ति, वाप्यो मैरेयपूर्णाश्च मृष्टमांसचयैर्वृताः। सर्वाः वाप्यः मैरेयपूर्णाः अभवन्। मैरेयं सुरा मद्यं, तेन पूर्णाः अभवन् वाप्यः। तथैव मृष्टमांसचयैः, अत्यन्तरुचिकरमांसानां समूहैः युक्ताः अभवन्। स्थानद्वयेपि मृष्टशब्दस्य रुचिकरम् इति अर्थः व्याख्यानकारैः लिखितः अस्ति। तस्मात् कारणात् शिष्टप्रयोगः अस्ति इति कारणतः एवं प्रयोक्तुं शक्येत इति मम आशयः। तो ग्रन्थकारस्तु लिखति
एषः प्रयोगः न तथा उचितः इति लिखति। भवतु, मदीयम् आशयम् अहं विवृतवान् अस्मि। अग्रे गच्छामः। 9अधिकशततमं पृष्ठं प्रथमं वाक्यमस्ति। निधानेन आगच्छति यानम्। वेगेन नागच्छति, यानं तु निधानेन आगच्छति। कस्मिन् अर्थे? वेगेन न, तस्य विरुद्धार्थः अपेक्षितः। तस्मिन् अर्थे वदन् अस्ति निधानेन आगच्छति। तथा न वक्तव्यं, मन्दम् इति प्रयोक्तव्यम्। नि इत्यनेन उपसर्गेण युक्तः धान्य धातुः स्थापनादीन् अर्थान् अवगमयति। निधीयते अत्र इति निधानम् अथवा निधिः, निधिः एव निधानम्। निधानं धर्माणां किमपि च विधानं नवमुदाम्। गङ्गालहर्याम् एतादृशः श्लोकः अस्ति। गङ्गा नाम धर्माणां निधानं, निधिः इत्यर्थे। अतः सः अर्थः अस्ति। तादृशस्य अर्थस्य अभिव्यञ्जने अत्र उपर्युक्ते वाक्ये तु मन्दगतिः इति वक्ता वक्तुम् इच्छति। वाहनं मन्दगत्या आगच्छति इति वक्तुम् इच्छति, किन्तु निधानम् इति शब्दस्य प्रयोगं कृतवान् अस्ति। तादृशस्य अर्थस्य अभिव्यञ्जने सामर्थ्यं नास्ति निधानपदस्य। अतः गतिमन्दतार्थे प्रयोगं नार्हति स च शब्दः। तर्हि किं वाक्यं वक्तव्यं? मन्दम् आगच्छति, मन्दवेगेन आगच्छति, एवं प्रयोगः वरम्। अग्रिमं वाक्यमस्ति। न्यायवादी अधिवक्ता इत्यपि वदामः तस्मिन् अर्थे। न्यायवादी अपराधं साधारं निरूपितवान्, साधारं न्यरूपयत्। अत्रापि सप्रमाणम् इति वक्तव्यम्। आधारपदस्य आश्रय साहाय्यादयः अर्थाः कोशकारैः उपवर्णिताः। प्रमाणपर्यायत्वेन तस्य प्रयोगः न केनापि कोशकारेण सूचितः। अपराधनिरूपणावसरे प्रमाणमेव अपेक्ष्यते। अतः सप्रमाणम् इत्यस्य शब्दस्य प्रयोगः श्रेयसे। साधारं वदति इति न वक्तव्यं, सप्रमाणं वदति इति अस्माभिः प्रयोगः करणीयः। अग्रिमं वाक्यमस्ति। कार्यक्रमस्य अन्ते छात्रैः मनरञ्जनकार्यक्रमाः दर्शिताः। कासुचित् मातृभाषासु एवं प्रयोगः स्यादेव, अस्मदीयभाषायां तु अस्ति एव। मनरञ्जनकार्यक्रमाः प्रदर्शिताः। मनोरञ्जनम् इति वक्तव्यम्। मनरञ्जनम् इति अपशब्दः। मनस् शब्दः सकारान्तः। रञ्जन शब्दे परे सकारास्य रेफे उत्वे गुणे च मनोरञ्जनम् इति रूपम्। विसर्गस्य लोपः तु नास्ति केनचिदपि सूत्रेण। मनःशब्दः अकारान्तः अपि न। अतः मनरञ्जनम् इति रूपं न साधु। अस्माकं सर्वेषां मित्रं सुहृत् कश्चन अस्ति, मनमोहनः इति प्रसिद्धः सः। वयं वदामः भवान् संस्कृते तु मनोमोहनः एव। स्वभाषायां मनमोहनः भवतु नाम, वयं तु मनोमोहनः इति वदामः। किमर्थम् इति चेत् मनमोहन इति शब्दः न भवति, मनोमोहन शब्दः भवति संस्कृतेन। मनःशब्दः इव अन्ये अपि केचन शब्दाः सकारान्ताः भवन्ति। तैः सह समाससमये विसर्गस्य विकारविषये अवधानवद्भिः
अस्माभिः भवितव्यम्। अन्यथा अशुद्धरूपाणां प्रयोगः भवितुम् अर्हति। कानिचन उदाहरणानि यथा मनोचिकित्सा। शरीरस्य तु चिकित्सा भवति, एवमेव मनसः अपि चिकित्सा भवति। कस्यचित् जनस्य मनोचिकित्सा अपेक्षिता इति वदामः, अशुद्धं मनश्चिकित्सा, मनश्चिकित्सा। तथैव मनसः प्रवृत्तिः मनोप्रवृत्तिः इति प्रयोगः क्रियते न भवति, तत्र तो मनः प्रवृत्तिः। विसर्गः तथैव तिष्ठति। मनस्य शब्दः सकारस्य विसर्गः भवति, विसर्गः तथैव तिष्ठति। मनोस्थैर्यं न मनस्थैर्यं। मनोप्रकृतिः इत्यपि न वक्तव्यं, मनः प्रकृतिः। मनैक्यं, मनस्य शब्दस्य ऐक्यशब्देन सह सन्धिः कर्तुम् इष्यते। मनैक्यम् इत्युच्यते न, मनस्य शब्दः अकारान्तः नास्ति। मन ऐक्यं तथैव तिष्ठति। मनोपरिवर्तनं, मनस्य शब्दः अग्रे परिवर्तनशब्दः अस्ति, किन्तु अत्रापि सकारस्य हशिचा इत्यनेन उत्वं भवति, गुणः भवति, मनोपरिवर्तनं भवति इति चिन्तयन्ते, तन्न भवति। किमर्थमिति चेत् अग्रे परिवर्तनं पकारः अस्ति, तस्मात् कारणात् उत्वं न भवति, मनः परिवर्तनम् इत्येव तिष्ठति। एवमेव ओजोपूर्णम्, ओजस्य शब्दः पूर्णशब्दः, अत्रापि ओजः पूर्णम् इत्येव, ओजोपूर्णम् इति न भवति। मनोल्लासः इत्यपि न भवति, मनस्य शब्दः। अतः अकारान्त मनशब्दः चेत् उल्लासशब्देन सह यदा सन्धिः भवति मनोल्लासः इति भवेत्, किन्तु तथा नास्ति। मनस्य शब्दः, तस्मात् कारणात् मन उल्लासः इत्येव रूपं सिद्धं भवति। अतः मनस्य शब्दस्य प्रयोगविषये, मनश्शब्दस्य प्रयोगविषये किञ्चित् जागरूकैः भवितव्यम्। किन्तु अत्रापि ग्रन्थकारः सरलम् एकं मार्गं दर्शयति। यदि सकारान्तस्य मनश्शब्दस्य प्रयोगे क्लेशः, तर्हि मानसशब्दः प्रयुज्यताम्। तस्मिन्नेव अर्थे मानसशब्दः अस्ति। स्वान्तं हृन् मानसं मनः। मनस्य शब्दः सकारान्तशब्दः, मानसशब्दः अकारान्तशब्दः अस्ति। मनो मानसयोः अर्थः समानः। मानसशब्दः अस्ति अकारान्तः। तदा च मानसचिकित्सा, मानसोल्लासः, मानसप्रकृतिः, मानसस्थैर्यं, मानसैक्यं, मानसपरिवर्तनम् इत्यादीनि रूपाणि सिद्ध्यन्ति एव। क्लेशः परिहृतः जातः। मनस्सिति सकारान्तशब्दस्य स्थाने अकारान्तस्य मानसशब्दस्य स्वीकरणेन अस्माकं क्लेशः परिहृतः भवति। सः उत्तमः सरलश्च मार्गः। 10,100तमे पृष्ठे अन्तिमं वाक्यम्। एतद् अस्मिन् अध्याये, चतुर्थे अध्याये अन्तिमं वाक्यमपि अस्ति। बालः परमालसी अस्ति। सर्वदा शयनं कृतवान् एव भवति, शयानः एव भवति। तस्य विषये वाक्यप्रयोगः क्रियते। सः बालः परमालसी अस्ति। आलसी इति न वक्तव्यम्, अलसः इति प्रयोक्तव्यम्।
परमशब्दमपि इच्छामः चेत् सः बालः परमालसः अस्ति इति वक्तव्यम्। अलसः इति प्रयोक्तव्यम्। यः न लसति सः भवति अलसः। यः न लसति सः अलसः। लस श्लेषणे इति धातुः अच् प्रत्ययः। अलसी इति रूपं तु प्रादेशिकभाषायाम्, अस्माकं प्रादेशिकभाषायां तथा प्रयोगः स्यात्। नाम गोविन्दः अत्यन्तम् आलसी अस्ति। किं भो भवान् किमर्थम् एवम् आलसी अस्ति इत्यादि वयं कदाचित् वदेम। प्रादेशिकभाषायां तथा प्रयोगः स्यात्, न तु संस्कृते। अतः स च शब्दः परिहरणीयः। आलसी इति शब्दः परिहरणीयः, अलसः इति शब्दः अस्ति एव। अतः अस्माकं सौकर्यमेव सिद्धम् अभवत्। मनसि स्पष्टा धारणा कर्तव्या, आलसी इति न वक्तव्यं, तस्मिन् अर्थे अलसः इति शब्दस्य प्रयोगः करणीयः। एतावदेव। एवं शुद्धिकौमुदी ग्रन्थस्य चतुर्थः अध्यायः समाप्तः। अग्रिमे सत्रे पञ्चमम् अध्यायं वयं पठिष्यामः। यदि शुद्धिकौमुदी पुस्तकं यस्य कस्यापि निकटे नास्ति, संस्कृतभारत्याः जालपृष्ठं यदस्ति तत्र गत्वा पुस्तकक्रयणमपि कर्तुं शक्नुवन्ति। अध्ययनसमये हस्ते पुस्तकम् अस्ति चेत् भवताम् इतोपि लाभाय। यथा पूर्वं यदि केऽपि संशयाः सन्ति, तगसिंहराजपुरोहितमहोदयाय भवद्भिः विलिख्य प्रेषणीयम्। नमो नमः।